एकादश स्कंदः अथ त्रयोविंशोऽध्यायः 23rd chapter from sloka 21 अर्तेनाल्पीयसाह्येते संरब्धादित्तमन्यवः यजन्त्याशु स्पृधो गृह्णन्ति सहसोत्सृज्य सौहृदम् लब्ध्वा जन्मामरप्रार्थ्यम् मानुष्यं तद्विजाग्र्यता तदनादृत्य ये स्वार्थं ग्रन्थि ह्यान्त्यशुभां गतिम् स्वर्गापवर्गयोर्द्वारं प्राप्य लोकमिमं पुमान् द्रविणे कोऽनुसज्जेत मर्त्योऽनर्थस्य धामनि देवर्षि पितृभूतानि ज्ञातीन् बन्धूंश्च भागिनः असंविभज्य जात्मानं यक्षवित्तः पतत्यधः यर्तयार्थे हया वित्तं प्रमत्तस्य वयो बलम् कुशलायेन सिद्ध्यन्ति जरटः किन्नु साधये तस्मात् संक्लिश्यते विद्वान् व्यर्थयार्थे हया सकृत्
कस्य चिन्मायया नूनं लोकोऽयं सुविमोहितः चिन्मायया नूनं लोकोऽयं सुविमोहितः कस्य चिन्मायया नूनं लोकोऽयं सुविमोहितः कस्मात् संविश्यते विद्वान् यत्तयार्थे हयासकृत् कस्य चिन्मायया नूनं लोकोऽयं सुविमोहितः किं धनैर्धनदैर्वा किं कामैर्वा कामदैरुत धनैर्वा किं कैर्वा कामदैरुत किं धनैर्वा किं कामैर्वा कामदैरुत मृत्युना ग्रस्यमानस्य कर्मभिर्मोत जन्मदैः मृत्युना ग्रस्यमानस्य कर्मभिर्मोत जन्मदैः मृत्युना ग्रस्यमानस्य कर्मभिर्मोत जन्मदैः किं धनैर्धनदैर्वा किं कामैर्वा कामदैरुत मृत्युना ग्रस्यमानस्य कर्मभिर्मोत जन्मदैः नूनं मे भगवान् तुष्टः सर्वदेवमयो हरिः नूनं मे भगवान् तुष्टः सर्वदेवमयो हरिः नूनं मे भगवान् तुष्टः सर्वदेवमयो हरिः येन नीतो दशामेतानिर्वेदश्चात्मनः प्लवः सोऽहं कालावशेषेण शोषयिष्येऽङ्गमात्मनः कालावशेषेण शोषयिष्येऽङ्गमात्मनः सोऽहं कालावशेषेण शोषयिष्येऽङ्गमात्मनः अप्रमत्तो किल स्वार्थे यदि स्यात् सिद्ध आत्मनि अप्रमत्तो किल स्वार्थे यदि स्यात् सिद्ध आत्मनि अप्रमत्तो किल स्वार्थे यदि स्यात् सिद्ध आत्मनि सोऽहं कालावशेषेण शोषयिष्येऽङ्गमात्मनः अप्रमत्तो किल स्वार्थे यदि स्यात् सिद्ध आत्मनि तत्र मां अनुमोदेरन् देवास्त्रिभुवनेश्वराः मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् तत्र मामनुमोदेन देवास्त्रिभुवनेश्वराः मुहूर्तेन ब्रह्मलोकं खट्वाङ्गः समसाधयत् श्रीभगवानुवाच श्रीभगवानुवाच इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः उन्मुच्य हृदयग्रन्थीन् शान्तो भिक्षुरभून्मुनिः श्रीभगवानुवाच इत्यभिप्रेत्य मनसा ह्यावन्त्यो द्विजसत्तमः उन्मुच्य हृदयग्रन्थीन् शान्तो भिक्षुरभून्मुनिः
स चचार महीमेतां संयतात्मेन्द्रियानिलः भिक्षार्थं नगरग्रामानसङ्गः लक्षितो विशत् भिक्षार्थं नगरग्रामानसङ्गः भिक्षार्थं नगरग्रामानसङ्गः लक्षितो विशत् स चचार महीमेतां संयतात्मेन्द्रियानिलः भिक्षार्थं नगरग्रामानसङ्गः लक्षितो विशत् तं वै प्रवयसं भिक्षुम् अवधूतम् असज्जनाः दृष्ट्वा पर्यभवन् भद्रभक्तिभिः परिभूतिभिः तं वै प्रवयसं भिक्षुम् अवधूतम् असज्जनाः दृष्ट्वा पर्यभवन् भद्रभक्तिभिः परिभूतिभिः केचित् त्रिवेणुं जगृहुः एके पात्रं कमण्डलुम् पीठं चैकेक्षसूत्रं च कन्थां क्षीरानि केचन प्रदाय च पुनस्तानि दर्शितानि आददुर्मुनेः अन्नं च वैक्ष्य सम्पन्नं मुञ्जानस्य सरित्तटे प्रदाय च पुनस्तानि दर्शितानि आददुर्मुनेः अन्नं च वैक्ष्य सम्पन्नं मुञ्जानस्य सरित्तटे मूत्रयन्ति च पापिष्टाः ष्टीवन्त्यस्य च मूर्धनि यत वाचं वाचयन्ति ताडयन्ति न वक्ति चेत् मूत्रयन्ति च पापिष्ठाः जीवन्त्यस्य च मूर्धनि यत वाचं वाचयन्ति ताडयन्ति न वक्ति चेत् तर्जयन्त्यपरे वाग्भिः तेनोऽयम् इति वादिनः तर्जयन्त्यपरे वाग्भिः तेनोऽयम् इति वादिनः तर्जयन्त्यपरे वाग्भिः तेनोऽयम् इति वादिनः बध्नन्ति रज्ज्वातं केचित् बध्यतामिति क्षिपन्त्येके वजानन्
एष धर्मध्वजः शठः क्षीणवेत्त इमां वृत्तिम् अग्रहीत् स्वजनोज्झितः क्षिपन्ते कैवदानन्दये धर्मध्वजः क्षीणवित्त इमां वृत्तिम् अग्रहीत् स्वजनोज्झितः अहो एष महासारो धृतिमान् गिरिराडिव पौनेन साधयत्यर्थं भगवदृढनिश्चयः इत्येके विहसन्त्येनम् एके दुर्वातयन्ति तम्बबन्धुर्निरुरुदुः यथा क्रीडनकं द्विजम् एवं स भौतिकं दुःखं दैविकं दैहिकं च यत् भोक्तव्यम् आत्मनोदिष्टं प्राप्तं अबुध्यत एवं स भौतिकं दुःखं दैविकं दैहिकं यत् परिभूत इमां गाथामगायत नराधमैः पातयद्विश्वधर्मस्थो धृतिमास्थाय सात्विकी श्री हरये नमः। श्री हरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।